प्रत्यैकतानताध्यानम् तदेवार्थमात्रनिर्भासस्वरूपशून्योमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गं पूर्वेभ्यः तदोपि बहिरङ्गं निर्बीजस्य वित्थानि निरोधसंस्कारयोरविभवप्रादुर्भावो निरोधक्षणचित्तान्ययो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारा सर्वार्थतैकाग्रतयोः क्षयोदयो चित्तस्य समाधिपरिणामः ततः पुनः सन्तोदितो तुल्यप्रत्ययो चित्तस्यैकाग्रतापरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामाव्याख्याता सन्तोदिता व्यपदेश्या धर्मानुपाती धर्मी समानत्वे परिणामनत्वे हेतुः परिणामत्रयसंयमादतीतानागतज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात् शङ्करस्तत्प्रविभागसंयमात् सर्वभूतरतज्ञानम् संस्कारात् साक्षात्करणे पूर्वजातिज्ञानं प्रत्ययस्य परचित्तज्ञानं न च तत्सलम्बनै तस्य विषयभूतत्वात् कायरूपसंयमात्तद्ग्रहे शक्तिस्तम्भे चक्षुप्रकाशसंप्रयोगान्तर्ध्यानम् एतेन शब्दाद्यन्तर्ध्यानमुक्तं सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् परान्तज्ञाननैरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रभृत्यालोपन्यासात् सूक्ष्मव्यवहित विप्रकृष्टज्ञानं भुवनज्ञानं सूर्ये संयमात् चन्द्रतारावीह्यज्ञानं ध्रुवे तद्गतिज्ञानं नाभिचक्रकायवीह्यज्ञानं कण्ठकूपेक्षिप्रिपासानिवृत्तिः कूर्मनाड्यस्थैर्यं मूर्धज्योतिषी सिद्धदर्शनं कण्ठकूपेक्षिप्रिपासानिवृत्तिः कूर्मनाड्यस्थैर्यं मूर्धज्योतिषी सिद्धदर्शनं प्रातिभात्वा सर्वं हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्तासङ्कीर्णयोः प्रत्ययाविशेषा भोगः सर्वार्थत्वात् स्वार्थ संयमात् पुरुषज्ञानं ततः प्रातिभाश्रवणवेदनादर्श स्वादवार्ता जायन्ते ते समाधावुपसर्गाव्युत्थानि सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदना च चित्तस्य परशरीरावेशम् उदानजय जलपङ्ककण्टकादि स्वसङ्ग उत्क्रान्तिश्च समानजया ज्वलनं श्रोत्राकाशयोः सम्बन्धसंयमादिव्यं श्रोत्रं कायाकाशयोः सम्बन्धसंयमा लघुतुल्यप्रसमापत्तिश्चाकाशगमनं बहिर्कल्पिता वृत्तिमहाविदेह ततः प्रकाशावरणक्षयः
स्वरूपसुक्त्वन्वयार्थवत् संयमाद्भूतजयः ततोऽणिमादिप्रादुर्भावो कायसम्पदधर्मनविघातश्च रूपलावण्यबलवज्रसङ्घननत्वानि कायसम्पत् ग्रहणस्वरूपास्मितान्वयार्थवत् संयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च सत्त्वपुरुषयोरन्यता ख्यातिमात्रस्य सर्वभावादिष्टतृत्वं सर्वज्ञातृत्वं च तद्वैराग्येदपि दोषबीजक्षये कैवल्यम् स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरानिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमाद्विवेकजं ज्ञानं जातिलक्षणदेशरन्यतानवच्छेदात् तुल्यौस्ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयम् अक्रमं चेति विवेकजं ज्ञानं सत्त्वपुरुषयोः सिद्धिसाम्ये कैवल्यमिति इति पतञ्जलि विरचिते योगसूत्रे तृतीयो विभूतिपादः।